ॐ गणेशाय नमः अस्य श्रीरामरक्षास्तोत्रमन्त्रस्य बुधकौशिकऋषिः श्रीसीतारामचन्द्रो देवता अनुष्टुप्छन्दः सीताशक्तिः श्रीमत् हनुमानकीलकं श्रीरामचन्द्रप्रीत्यर्थे जपे विनियोगः अत ध्यानं धृतशरधनुषम् बद्धपद्मासनस्तं पीतं वासो वसानं नवकमल दल, स्पर्धिनेत्रं प्रसन्नं वामाङ्कारोढसीतामुखकमलमिलल्लोचनं नीरदाभं नानालङ्कारदीप्तं दधतमुरुचटामण्डलं रामचन्द्रम् इति ध्यानम् चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं एक पुंसां महापातकनाशनं ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकीलक्ष्मणोपेतं जटामुकुटमण्डितं सासितूणधनुर्बाण पाणिं नक्तं चरान्तकं स्वलीलया जगत्त्रातुम् आविर्भूतमजं विभुं रामरक्षां पठेत् प्राज्ञः पापग्नीं सर्वकामदाम् शिरो मे पातु भालं दशरथात्मजः कौसल्येयोधृशो पातु विश्वामित्रप्रियः श्रुतिः घ्राणं पातु मखत्रातां मुखं सौमित्रिवत्सलः जिहां विद्यानिधिः पातु कण्ठं भरतवन्दितः स्कन्ध्यो दिव्यायुधः पातु भुजो भग्नेशकार्मुकः करो सीतापति पातु हृदयं जामदग्न्यजित् मद्यं पातु खर नाभिं जाम्बवदाश्रयः सुग्रीवेशक्कटी पातु शक्तिनि हनुमत्प्रभुः उरु पातु रक्षः कुलविनाशकृत् जानुनि सेतुकृत् पातु जङ्गे दशमुखान्तकः पादो विभीषणः श्रीतः पातु रामोः वपुः एतां रामबलोपेतां रक्षां यः सुकृति पठेत् सचिरायुः सुखी पुत्री विजयी विनयी भवेत् पातालभूतलव्योमचारिणश्चद्मचारिणः न द्रष्टुमपि शक्तास्ते रक्षितं रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैर्मुक्तिं मुक्तिं च विन्दति जगज्जैत्रैकमन्त्रेण रामनाम्नाभिरक्षितं यः कण्ठे धारये तस्य करस्था सर्वसिद्धयः वज्रपञ्जरनामेदं यो रामकवचं स्मरेत् अव्याहताज्ञः सर्वत्र लभते जय मङ्गलम् आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हरः तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः आरामः कल्पवृक्षाणां विरामः सकलां पदाम् अभिरामस्त्रिलोकानां रामः श्रीमान् स नः प्रभुः तरुणौ रूपसम्पन्नौ सुकुमारो महाबलौ पुण्डरीकविशालाक्षौ चिरकृष्णाजिनाम्बरौ लमूलाशिनौ दान्तौ तापसौ ब्रह्मचारिणौ पुत्रो दशरथस्यैतौ भ्रातरौ रामलक्ष्मणौ शरण्यो सर्वसत्त्वानां श्रेष्ठौ सर्वधनुष्मताम् रक्षः कुलनिहन्तारौ त्रायेतान्नो रघूतमौ धनुषा विशुस्पृशा वक्षयाशु गनिशङ्गसङ्गिनौ रक्षणाय मम रामलक्ष्मणा वग्रतः पथि सदैव गच्छतां सन्नद्धः कवची खड्गी धरो युवा गच्छन्मनोरथोऽस्माकं रामं पातु स लक्ष्मणः रामो दाशरथीशूरो लक्ष्मणानुचरो बली काकुस्तः पुरुषः पूर्ण कौसल्येयो रघुतमः वेदान्तवेद्यो यज्ञेशः पुराणपुरुषोत्तमः जानकीवल्लभः श्रीमान् अप्रमेयः पराक्रमः इत्येतानि जपन्नित्यं मदभक्त श्रद्धयान्वितः अश्वमेधाधिकं पुण्यं सम्प्राप्नोति न संशयः रामं दूर्वादलश्यामं पद्माक्षं पीतवाससं स्तुवन्ति नामभिर्दिव्यैर्न ते संसारिणो नरः रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुस्थं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकम् रघुनन्दनं लोकाभिरामं रणरङ्गधीरम् राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरन्तम् श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुतत्तुल्य